त्यागफलं भवेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सन्नं त्यक्त्वा फलं चैव स त्यागः सात्विको मतः न द्वेष्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि हेयभृता शक्यं कर्तव्यान्यशेषतः त्यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं दृष्टं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रीत्य न तु सन्न्यासिनां क्वचित् पञ्चेतानि महाबाहो कारणानि निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च कृतकल्पितं विविधाश्च प्रकृतिचेष्टा दैवं चैवात्र पञ्चमं शरीरवाङ्मनोभिर्यत् कर्म प्रारब्धेनः न्यायं वा विपरीतं वा पञ्चेते तस्य हेतवः तत्रैवं सतिवर्तारम् आत्मानं केवलं तु यः पश्यति अप्रकृतित्वा न स पश्यति दुर्मतिः यस्य नाहं कृतो भावो बुद्धिर्यस्य न विद्यते अथवापि स इमान् लोकान् न हन्ति न निवर्तते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना करणं कर्म कर्तेति त्रिविधा कर्मसङ्ग्रहः ज्ञानं कर्म च कर्ता च त्रिरेव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन यज्ज्ञानं नानाभावान् कल्पितान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत्तु कृत्स्नवदेकस्मिन् कार्ये सक्तं हेतुकम् अतत्पार्थवदल्पं च तत्तामसमुदाहृतं नियतं सङ्गरहितं अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म सामर्थ्यारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनपेक्षकपौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो नम्वादि मृत्युत्साहसमन्वितः सिद्ध्यसिद्धो निर्विकारः कर्ता सात्विक उच्यते भावी कर्मफलप्रेप्सु युद्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतस्तब्धः शशोर्निष्कृतिपूर्णसः विषादी दीर्घसूत्री च कर्ता तामसो उच्यते बुद्धेर्भेदं हृदेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानं विशेषेण दुःखत्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयावहे बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च
निद्रालस्य सकालोत्थं तत्तामसमुदाहृतं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेहि सात्त्विकैर्मुनैः ब्राह्मणक्षत्रियवैश्याः शूद्राणां च कर्माणि प्रवृत्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तवः शौचं शान्तिराजवमेव च ज्ञानविज्ञानमास्तिक्यं ब्रह्मकर्मस्वभावजं शौर्यं तेजोधृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्मस्वभावजं कृषिगोरक्षवाणिज्यं वैश्यकर्मस्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यनिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषमपि न विद्यते सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृता असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं विलम्ब्य च शब्दादिविषयान् स्नेहा रागद्वेषो विदस्य च विविक्तसेवी नवाशी यद्वाक्काय मानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं परं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यभिसिता कुर्वाणो मध्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् करिष्यति अथ चेत्त्वम् अहङ्कारं न शोषसि विनश्यसि यत् अहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां वियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भावयन् सर्वभूतानि यत्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विदुष्यैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा
भक्तिमयी परां कृत्वा मामेवैष्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अध्येषते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टमस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभालोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतत् सम्पाद्य त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्ध्वा त्वत्प्रसादात् मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रोषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एतद्गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संस्मृत्य संवादमिममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपम् अत्यद्भुतं हरे विस्मयो मे महाराजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवानीतिर्मतिर्मः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टोत्तरोऽध्यायः। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। श्रीमद्भगवद्गीता की गीता जयंती महोत्सव की हरे कृष्णा। बहुत बहुत धन्यवाद राम पिता प्रभु और विश्ववाणी इन्होंने इतनी अच्छी तरह से आज के इस पावन दिन पर भगवद गीता का रिसाइटेशन पूरा लीड किया है। हम देखते हैं कैसे भक्तों के संग में रहने के कारण कैसे हमने 18 अध्याय और 700 श्लोकों का उच्चारण पूर्ण किया, समझ में नहीं आया। तो कुछ महत्वपूर्ण अनाउंसमेंट्स है, सभी से रिक्वेस्ट है कृपया बैठे रहिए। तो जिन भक्तों ने गीता रिसाइटेशन में पार्टिसिपेट किया है उनके लिए प्रसाद की व्यवस्था है। तो किन भक्तों को कूपन अभी तक नहीं मिला है, जो 10:30 बजे से पहले आए थे लेकिन प्रसाद को कूपन नहीं मिला है, जो 10:30 से पहले आए, तो माता जी से रिक्वेस्ट है कि आप